ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। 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 ॐ राक्षसेशाय विद्महे बलराजाय धीमहि
तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे
बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ
राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः
प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे
बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ
राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि
तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे
बलराजाय ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। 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 ॐ राक्षसेशाय विद्महे
बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ
राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि
तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे
बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्। ॐ राक्षसेशाय विद्महे बलराजाय धीमहि तन्नः मूषकः प्रचोदयात्।